सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कूपः कस्य? कश्चन ग्रामः। तत्र काचित् वृद्धा निवसति स्म। तस्याः गृहस्य पार्श्वे कश्चन कूपः आसीत्। सा वृद्धा ततः एव जलम् आनीय दैनन्दिनकार्याणि निर्वर्तयति स्म। तस्याः गृहस्य पार्श्वे भैरवः नाम कश्चन दुष्टः निवसति स्म। परपीडनात् एव तस्य महान् सन्तोषः। कदाचित् सः वृद्धायाः कूपं स्वस्य इति प्रतिपादयन् तस्य उपयोगम् आरब्धवान्। कूपसमीपे आगमनाय अपि वृद्धायै अनुमतिं न दत्तवान्। भैरवस्य सेवकाः अपि दुष्टाः आसन्। अतः ग्रामजनाः तस्मात् भीताः भवन्ति स्म सर्वदा। कूपः भैरवेण वशीकृतः इत्यतः वृद्धायाः कष्टम् आरब्धम्। पानजलाय अपि तया अन्यः आश्रयणीयः अभवत्। एतस्मात् खिन्ना सा राजधानीं गत्वा एतं विषयं राजानं निवेदितवती। राजा अहं विचारयिष्यामि इति उक्त्वा तां ततः प्रेषितवान्। गुप्तचरद्वारा राजा ज्ञातवान् यत् वृद्धायाः वृत्तान्तं सत्यम् इति। अतः अनन्तरदिने सः तं ग्रामं गत्वा वृद्धायाः गृहं विचार्य तस्याः कूपसमीपं गत्वा स्थितवान्। तस्य आगमनं ज्ञात्वा बहवः जनाः अपि तत्र उपस्थिताः। परितः अवलोक्य राजा उच्चैः उक्तवान्, एषः कूपः कस्य? अहं येषु दिनेषु ज्ञातवान् यत् एतस्मिन् कूपे महती सम्पत् आसीत् इति। अतः एषः कस्य इति अहं ज्ञातुमिच्छामि इति। सर्वे ग्रामजनाः उक्तवन्तः, एषः कूपः इदानीं भैरवस्य जातः अस्ति इति। राजा भैरवं कोपेन पश्यन् अवदत्, भोः, कूपे स्थिता सम्पत्तिः क्वा गता? तां भवानेव स्वीकृतवान् स्यात्, भवतः पिता वा स्वीकृतवान् स्यात्। कूपादिषु विद्यमाना सम्पत् राजकोषाधीनं स्यात्। अतः सा सम्पत्तिः भवता इदानीमेव अर्पणीया, अन्यथा कारागारवासः अनुभोक्तव्यः भवेत् इति। एतत् श्रुत्वा भीतः भैरवः झटिति, एषः कूपः मम न, एषः कूपः एतस्याः वृद्धायाः एव इति उक्तवान्। सत्यमुच्यते खलु भवता? राजा पुनः अपृच्छत्। अहं सत्यमेव वदामि महाराजा, एषः कूपः एतस्याः वृद्धायाः एव इति अवदत् भैरवः। अस्तु नाम इति तम् उक्त्वा राजा वृद्धां पश्यन् अवदत्, एषः भैरवः सर्वेषां पुरतः अङ्गीकृतवान् अस्ति यत् एषः कूपः भवत्याः इति। इतः परं भवती एतस्य उपयोगं करोतु क्लेशं विना। यदि एषः पुनः कामपि पीडां दातुम् उद्यतः भवेत् तर्हि अस्मदीयान् जनान् भवती सूचयतु, ते एतं निगृहीष्यन्ति इति। एवं चातुर्येण न्यायनिर्णयं कृतवतः राज्ञः नाम रणजित्सिंहः इति।
सः पञ्जाबस्य शासकः आसीत्। एतस्य शासनकाले एव अमृतसरसि स्थितः सुवर्णालयः निर्मितः।